सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। वार्तावल्याः शुभाकांक्षिभ्यः प्रियदर्शकेभ्यः सहभावं प्रकटयन्तः नः सादरं प्रणतयः। स्वागतमस्तु समेषां भवताम्। अहमस्मि लता। अज्ञानतमः अपावृत्य प्रकाशमार्गं निर्दिशन्तः दर्शकाः अहं नीतीश भारद्वाजः अपि सादरम् अभिवन्दे। लते, सकलमपि संस्कृतवाङ्मयं वस्तुतः जीवनोपयोगी विषय सम्मिलितमस्ति। तत्र च भगवतः श्रीकृष्णस्य मुखात् निर्गता श्रीमद्भगवद्गीता न केवलं सामान्य जीवनं प्रत्युत योगिनाम् आचरणं सम्यक् जीवनदर्शनं च प्रस्तौति। यथा नाम अत्र अद्यतने सुभाषिते परिलक्ष्यते। समङ्काय शिरोग्रीवं धारयन्नचलं स्थिरः सम्प्रेक्ष्य नासिकाग्रं स्वं दिशश्चानवलोकयन्। रीढ़, गर्दन एवं सिर को सीधी रेखा में स्थिर रखकर योगी को चारों दिशाओं में न देखते हुए अपनी आंखों को नासिका के मूल अर्थात भौहों के मध्य बिंदु पर केंद्रित कर स्थिर होकर बैठ जाना चाहिए। Firmly holding the spine, neck and head erect and motionless, let the yogi focus his eyes at the starting place of the nose. That is the spot between the two eyebrows, and let him not gaze around in various directions. वीक्षकाः, क्रमः एषः आगतः अधुना केन्द्रज प्रभागतम्। मुम्बई नगरे आसप्ताहम् आचर्यमाणः 18 राष्ट्रिय चलच्चित्र महोत्सवः समारब्धः। एतस्मिन् महोत्सवे 59 देशानां 14,300 लघुकथादीनि चलच्चित्राणि प्रदर्शयिष्यन्ते। उद्घाटन चलच्चित्राणां दिल्ली, कोलकाता, चेन्नई, पुणे नगरेषु भविष्यति प्रदर्शनम्। संस्कृतेः समग्रतत्त्वानां तथ्यानां च प्रभावपूर्णरीत्या प्रदर्शनार्थं भाषायाः महत्त्वपूर्णं स्थानं ध्यात्वा कृतसङ्कल्पितेषु संस्थानेषु अन्यतमः विश्वहिन्दूपरिषदः संस्कृतविभागः मुख्यतया संस्कृतसम्भाषणे कुशलानां प्रशिक्षणार्थिनां समर्थसमूहं समये समये सज्जं करोति। एतस्मिन् हि क्रमे विश्वहिन्दूपरिषदः संस्कृतायामेन 11 दिवसीयस्य राष्ट्रियस्य आवासीय संस्कृतप्रशिक्षणवर्गस्य सफलायोजनम् अभवत्। कार्यक्रमस्य समापनसत्रे उपस्थिताः गणमान्याः शताधिक प्रशिक्षार्थिनः प्रबोधितवन्तः। व्यायामात् लभते स्वास्थ्यं दीर्घायुष्यं बलं सुखम् आरोग्यं परमं भाग्यं स्वास्थ्यं सर्वार्थ साधनम्। दर्शकाः, योगः मानव जीवनाय महत्वपूर्णा अप्रतिमा च साधना अस्ति। योगः अवसादस्य रोगाणां च अपाकरणे सहायकः तु अस्ति एव, सहैव जीवने सहैव गुणवत्तायाः अथ सम्पूर्णतया सुस्वास्थ्याय सुमार्गमपि द्योतयति। अद्यतने वृत्तप्रस्तुतिक्रमे योग विषयाधारितान् विषयान् प्रस्तोतुं विशेषतः सज्जमस्ति वार्तावलीदलम्। योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। महर्षि पतञ्जलिना प्रदत्तः विशिष्टोपहारः अस्ति योगः। अयं हि जनसामान्यान् त्रिविधतापादिभ्यः संरक्षते। योगः भारतीय जीवनचर्यायाम् अन्वितः अस्ति। विश्वं च अधुना एतदर्थं भारतं भारतीय जीवनचर्यां च अनुसरति। महर्षि पतञ्जलिः यम नियमासन प्राणायाम प्रत्याहार धारणा ध्यान समाधयोष्टावङ्गानि
इत्थं योगस्य 8 अङ्गानि योगसूत्रग्रन्थे प्रतिपादितवान्। एतेषु एव आसनप्राणायामधारणादीनाम् अभ्यासः प्राचुर्येण लोके दृश्यमानः अस्ति। सम्प्रति सम्पूर्णे भारते न अपितु समग्रे विश्वे सर्वत्र योगशास्त्रस्य चर्चा सर्वत्र भवति। योगशास्त्रम् अस्माकं प्राणभूतशास्त्रम् अस्ति। अस्माकं गणितशास्त्रे किं भवति? अन्तराभावत्वम् इति योगत्वम्। योगः कर्मसु कौशलम्। योगः समत्त उच्यते। महर्षि पतंजलिना कथितं योगः चित्तवृत्ति निरोधः। आसन्नप्रायः अस्ति पुनरपि अन्ताराष्ट्रियः योगदिवसः। प्रतिवर्षं जून मासिके 21 दिनाङ्के अन्ताराष्ट्रियः योगदिवसः आचर्यते इति विदितमेव। ऐषमः अस्ति एतस्य दिनविशेषस्य 10मं संस्करणम्। प्रधानमन्त्रिणः नरेन्द्रमोदिनः प्रयासेन अयं दिवसः विश्वस्मिन् महोत्सवरूपेण आचर्यमाणः अस्ति। 15अधिक-2000तमे वर्षे जून मासिके 21 दिनाङ्के प्रथमवारम् अन्ताराष्ट्रियः योगदिवसः आचरितं गतः आसीत्। तदारभ्य विश्वस्मिन् उपद्विशत देशाः एतद्दिनम् आचरन्ति। प्रतिवर्षम् अन्ताराष्ट्रिययोगदिवसस्य एकः विषयः भवति। ऐषमः विषयः अस्ति स्वस्मै समाजाय च योगः। योगदिवसमालक्ष्य देशस्य विभिन्नराज्येषु कार्यक्रमाः प्रवर्तमानाः सन्ति। पुनः च आयोजनक्रमः एषः न केवलं देशपर्यन्तम् अपितु विदेशेषु अपि अन्ताराष्ट्रिययोगदिवसानुषङ्गेन योगशिबिराणि आयोज्यमानानि सन्ति। प्राशासनिकसंस्थाः, योगसंस्थाः अथ सर्वे अपि ऐषमः योगोत्सवम् आचरितुम् ऊर्जान्विताः सन्ति। पुनः च आयोजनक्रमः एषः न केवलं भारतदेशपर्यन्तम् अस्ति अपितु विदेशेषु अपि अन्ताराष्ट्रिययोगदिवसानुषङ्गेन योगशिबिराणि आयोज्यमानानि सन्ति। प्राशासनिकसंस्थाः, योगसंस्थाः अथ सर्वे अपि ऐषमः योगोत्सवम् आचरितुम् ऊर्जान्विताः सन्ति। भारतीयरिक्थभूतस्य योगस्य माहात्म्यं जानन्तः समे अपि लोकाः सुखिनः स्थातुं सततं योगशरणं किं वा योगेश्वरशरणम् आश्रयन्तः राजमानाः च आलक्ष्यन्ते। गवीषद्विवेदि विहितं वार्तावलिवृत्तं डीडी न्यूज़। स्वास्थ्य से जुड़ी महत्वपूर्ण बात, देश के प्रख्यात विशेषज्ञों के साथ व्यस्त जीवन में रखें अपने स्वास्थ्य का ध्यान। सेहत के लिए जरूरी है पोषण, साथ ही रोजाना करें व्यायाम। कैसे हो रोग के लक्षणों की पहचान, बीमारियों की कैसे करें रोकथाम। यदि आप हैं किसी रोग से परेशान, फोन और ईमेल के माध्यम से पूछें अपना सवाल। विशेषज्ञों से मिलेगा सही समाधान। देखिए स्वास्थ्य से जुड़ा विशेष कार्यक्रम टोटल हेल्थ हर शनिवार और रविवार सुबह 8:30 बजे सिर्फ डीडी न्यूज़ पर। पुनरपि स्वागतं वार्तावली कार्यक्रमे समेषामपि दर्शकानां। योगाभ्यासेन जीवने शान्तिः, सन्तुलनम्, आनन्दः च आयाति। आत्मसमर्पणस्य, स्वाध्यायस्य च भावना विकसिता भवति। लते, योगमय एतस्मिन् वातावरणे अद्य त्रिज्या साक्षात्काराय योगविषये एव चर्चा भविष्यति वा? आम्, सत्यम्। अद्य त्रिज्या साक्षात्काराय अन्तर्जालमाध्यमेन अस्माकं सहयोगिना साधितसम्पर्कः अस्ति पारंपरिक गुरुकुल परिवेशे प्रशिक्षितः योग वेद वेदांतादि विज्ञान विशारदः डॉक्टर विनयचंद्र बनवाथी वर्यः।
नमो नमः दर्शकाः। अद्य योगसंवादार्थम् अस्माभिः सम्पर्कः साधितः अस्ति। असौ वर्तते प्रसिद्धः योगगुरुः अथ संस्कृतविद् अपि। असौ अस्ति अत्र उपस्थितः अस्मत् समक्षं डॉक्टर विनय चन्द्रवर्यः। महोदय स्वागतमस्ति। अहं स्वागतं करोमि वार्तावल्यां। प्रथमप्रश्नः मम यत् वस्तुतः येऽपि योगाचार्याः भवन्ति ते प्रायशः संस्कृताध्ययनं तथा न कुर्वन्ति, एवं तथा अनुभूतिः भवति, सर्वत्र दृश्यते अपि। परन्तु भवान् साक्षात् संस्कृतमपि अधीतवान् अथ योगविषये अपि भवान् पारङ्गतः एव। विशेषेण ये योगाभ्यासं कुर्वन्ति तेभ्यो मम इदं वचनं भवति यत् निश्चयेन संस्कृतस्यापि अध्ययनं च कुर्वन्तु इति। यतोहि अद्य योगस्य विशेषे बहु महत्वाकांक्षा, योगस्य विषये आदरः, योगस्य विषये स्वीकारः बहु अस्ति सर्वत्रापि। यस्मिन् कस्मिन् देशे वा भवतु, प्रदेशे वा भवतु, योगस्य गतिः नास्ति इति न। एतादृश अवस्थायां बहूनां यदा योग अध्ययने अभ्यसने च आदरः वर्तते तदानीम् अस्माकम् इदं दायित्वं भवति यत् अथेंटिक्, यत् ऋषिमूलं या विद्या वर्तते तदेव प्रदेया भवति। यदि आर्षविद्या देया, यदि ऋषिप्रणीतयोगविद्या देया, तर्हि संस्कृत अध्ययनेन संस्कृतमाध्यमेनैव भवति। तो हि आसनानां नामानि वा भवन्तु, प्राणायामस्य विषये वा भवन्तु, अथवा विशेषतत्त्वशास्त्रस्य विषये वा भवतु, यदि सम्यक् अवगमनं ज्ञानं यदि भवेत् तर्हि संस्कृत अध्ययनम् अनिवार्यं भवति। तत्रापि योगस्य अभ्यासने, योगस्य पाठने च सांख्यदर्शनस्य परिचयः, योगदर्शनस्य परिचयः, योगसूत्राणाम् अध्ययनं, पुनः हठयोगे हठयोगप्रदीपिका आदि ग्रन्थानां च अध्ययनम् अनिवार्यमस्ति। अतः यदि एतत् पाठनीयम् अथवा पठनीयं चेत् संस्कृत अध्ययनम् अपेक्षितमेव। अतः संस्कृतस्य योगस्य च अध्ययनं सममेव चलति इति मत्वा ये ये योगे आसक्ताः भवन्ति ते सर्वेऽपि संस्कृत अध्ययने अभ्यासे च प्रयासं कुर्युः इति मम निश्चिता मतिः। महोदय, अत्र भवता सैद्धान्तिकविषये तु बहु किमपि विज्ञापितं, परन्तु अहं प्रायोगिकविषये ज्ञातुकामः यत् श्वास प्रश्वास निश्वासादीनां तत्र का स्थितिः भवति योगाभ्यासक्रमे। सामान्यतया किं भवति, अस्माकं मनः अस्माकं श्वास प्रश्वास गत्योः उपरि न भवति। मनः तु अन्यत्र भवति, एतत् कार्यम् अत्यन्तं सहजरूपेण साक्षात् चलति। किन्तु यदा मनसः अवधारणम् एतस्य प्राणस्य गतेः उपरि भवति तदानीं सहजं मनः शान्तताम् आप्नोति। यदि वयं योग एनाटमी दृष्ट्या पश्यामः चेत् तत्र विशेषेण कार्यद्वयं देहे सर्वदा चलति। एकमस्ति स्टिमुलेटिंग एक्टिविटी, अपरमस्ति स्लोइंग डाउन एक्टिविटी इति। अर्थात् पैरासिम्पथेटिक एक्टिविटी यदस्ति तद् देहं शान्तं करोति, सिम्पथेटिक एक्टिविटी यदस्ति तद् देहे गतिम् आतनोति। वेगः, गतिः इत्यादिकं सिम्पथेटिक एक्टिविटी कार्यं, शान्तता, समाधानम् इत्यादिकं सर्वं पैरासिम्पथेटिक एक्टिविटी इति वदामः। अस्तु। यदा अस्माकं सिम्पथेटिक एक्टिविटी अधिकं भवति साक्षात् तत्र ज्ञायते श्वासगतौ व्यत्ययः भवति। अस्माकं श्वासः दीर्घः न भवति। यदा देहे अत्यन्तम् एक्टिविटी चलति, कार्यं चलति, तदानीं श्वासः बहु लघुः भवति। अनन्तरं तत्र स्थैर्यमपि न भवति, स्थिरता नास्ति, गौरवं नास्ति। एतद्वयम् एतस्य लक्षणं यत् देहः अत्यन्तं वेगेन कार्यं कुर्वदस्ति इति। देहः कदाचित् वेगेन कार्यं करोति चेत् चिन्ता नास्ति, तथैव कर्तव्यम्। पञ्चमापकं श्वासः भवति चेत् पञ्चमापकं प्रश्वासः भवेत्। एवं श्वास प्रश्वासयोः गति सम्पादनीया। पुनश्च
यदि देहे इतोपि तस्य निधानीकरणं कर्तव्यं चेत् प्रश्वासः दीर्घः भवेत् श्वासापेक्षया। एवं उपायः लघुः किन्तु परिणामः बहु दृश्यते एतेन कारणेन। अतः प्राणायामस्य प्रयोजनं प्रयोगश्च परिणामश्च अत्यन्तं वेगेन द्रष्टुं शक्नुमः। अहं ज्ञातुकामः यत् तेषु देशेषु यूरोपीयदेशेषु अथवा संयुक्तराज्य अमेरिकादेशे अथवा अन्यत्र अपि कथमिव योगविषये जनाः जागरूकाः सन्ति। नाम केवलं ते प्राणायामे एव तत्र अधिकं ध्यानं प्रयच्छन्ति अथवा ते केवलं तत्र योगासनानि यानि भवन्ति तत्रैव ते स्निग्धाः तत्र आलक्ष्यन्ते। अहम् ऐर्लैण्ड् मध्ये पाठयामि, तद्वदेव बेल्जियं मध्ये, अनन्तरं स्विट्जर्लैण्ड् मध्ये 10 वर्षेषु पाठयन् अस्मि। तत्र सामान्यगतिः एवं भवति, देहसमस्यातः आरम्भः, किन्तु मार्गे विशेषानुभवः कथं भवति, किं भवति इति ज्ञातुं कौतुकम्, अध्ययनशीलता आगच्छति। यदा टीचर् ट्रेनिङ्ग् कोर्स् कुर्वन्ति ते योगा टीचर्स् भवेयुः इति न कुर्वन्ति। इतोपि तेषाम् अधिगमने इतोपि दार्ढ्यम् आगच्छतु, इतोपि ज्ञानं सम्यक् सम्पादितं भवति इति मत्वा ते टीचर् ट्रेनिङ्ग् कोर्स् कुर्वन्ति। किन्तु ततः एव एतेन आकर्षिताः सन्तः टीचर्स् अपि भवन्ति। सत्यम्। एतत्तु सामान्यगतिः दृश्यते। अतः आधुनिकप्रपञ्चे यत् लैफ् स्टैल् डिजीस् इति वदामः अथवा स्ट्रेस् बाण्ड् डिजीसस् इति वदामः, तस्य आधिक्यं वर्तते। एतत् जनान् एतस्मिन् विषये नोदयदस्ति। आम्, सत्यं। राष्ट्रियशिक्षानीत्यां या परामर्शदात्री समितिः आसीत् तस्याः समितेः अपि भवान् तत्र मुख्यत्वं निर्व्यूढवान्। अहं ज्ञातुकामः यत् कथमिव तत्र योगस्य यः विषयः अस्ति तत्र विभिन्नेषु स्तरेषु कथमिव पाठनीयः इति भवता तत्र किं परामृष्टम्? विशेषेण NEP डॉक्युमेंट मध्ये 5-6 क्षेत्रेषु योगस्य प्राधान्यरूपेण उल्लेखः दृश्यते। एकन्तु योग अभ्यासः कदा प्रारम्भणीयः इति चेत् 6th to 8th ग्रेड् मध्ये एव एतस्य आरम्भः भवेत् इति एकत्र उपन्यासः वर्तते। पुनः अन्यदपि अस्ति, विशेषेण हेल्त् प्राक्टिसस् विषये यदा चर्चा चलति, अर्थात् स्वास्थ्य संरक्षणं कथं भवेत्, स्वास्थ्य संरक्षण साधनानि कानि इत्यादिकं यदा चिन्त्यते, तत्रापि भारतीयमूल शास्त्राणि परिचाययानि इति तत्रापि कथयन्ति। अर्थात् मेडिकल ये अध्ययनं कुर्वन्ति तेपि एतद्विषये किञ्चित् तेषाम् अध्ययनं भवेत् इत्यादिकं। पुनः अन्यत्र अस्ति यत् पाश्चात्याः विदेशीयाः भारतं प्रति आगच्छेयुः, भारतीयज्ञानपरम्परायाः परिचयं प्राप्नुयुः। तत्र के विषयाः नाम योगस्य विषये महती आसक्तिर्वर्तते। अतः योगसम्बद्ध कोर्सस् कर्तव्यं, तेन च विदेशीय विद्यार्थिनः आकृष्टाः भवन्ति इत्यपि उच्यते। अर्थात् बहुत्र एवं योगस्य अध्ययनसौकर्यं कल्पितं वर्तते। योगस्य प्रयोजनमपि ज्ञात्वा तस्य कुत्र निवेशः कर्तव्यः, न केवलं भारतीयानां कृते किन्तु विदेशीय छात्राणां कृते तान् आकर्षयितुमपि तत्र उल्लेखः दृश्यते NEP मध्ये। शोभनं महोदय, तत्र भवता विशेषतः तत्र स्वानुभवजातम् अत्र प्रस्तुतं। मन्ये अस्मदीयाः येऽपि दर्शकाः सन्ति, येऽपि साधारणाः योगप्रेमिणः सन्ति, तेऽपि सर्वे उपकृताः नाम अनुभवेयुः यत् एवं न केवलं योगस्य प्रसारः भारते एव अपि तु विदेशेषु अपि अस्ति इति। तावतहं वार्तावलीपक्षतः अत्र भवते विशेषतः धन्यवादान् ज्ञापयन् अस्मि। नमो नमः। धन्यवादाः च। धन्यवादः। दुनिया की सबसे तेज रफ्तार और 5वीं सबसे बड़ी अर्थव्यवस्था
विश्व स्तर के बुनियादी ढांचे, भारत की फिनटेक क्रांति की कहानी मेक इन इंडिया और स्टार्टअप इंडिया की सफलता की, आर्थिक जगत की सुर्खियां, आम आदमी के लिए क्या है मायने, शेयर बाजार और दूसरे फाइनेंशियल मार्केट्स के तमाम अपडेट्स, कारोबार जगत की बड़ी खबरों का सटीक और सरल विश्लेषण। देखिए इकोनॉमी टुडे सोमवार से शुक्रवार सुबह 9:30 बजे सिर्फ डीडी न्यूज पर। चाय की प्याली के साथ खबरों से भरी नई सुबह, देश की राजनीति, आम जन की कहानी, विदेशों की हलचल, कारोबार का गुणा भाग, खेल का मैदान, मनोरंजन और ज्ञान विज्ञान, विरासत और संस्कृति के साथ सेहत की बात और ग्लैमर का तड़का। सोमवार से शुक्रवार सुबह 8 से 9 बजे। सुकून से भरा नया सवेरा। पुनरपि स्वागतं वार्तावली कार्यक्रमे समेषामपि दर्शकानां। दर्शकाः विशिष्टमेतमङ्कं वीक्ष्य भवन्तः स्वीयप्रतिक्रियाः अवश्यम् अस्मभ्यं प्रेषयन्तु। दर्शकाः समयः समायातः अधुना अङ्कसमापनाय। आगामि सप्ताहे च अभिनवं प्रस्तुतिजातमादाय पुनरपि उपस्थास्यामः। सर्वेभ्यः सौख्य समृद्धये शुभचिन्तनपूर्वकं प्रयामः वयं। नमो नमः। मनः प्रसादः सौम्यत्वं मौनमात्मविनिग्रहः भावसंशुद्धिरित्येतत्तपो मानसमुच्यते। मनः प्रसादः सौम्यत्वं मौनमात्मविनिग्रहः भावसंशुद्धिरित्येतत्तपो मानसमुच्यते। मनः प्रसादः सौम्यत्वं मौनमात्मविनिग्रहः भावसंशुद्धिरित्येतत्तपो मानसमुच्यते। तपो मानसमुच्यते। तपो मानसमुच्यते।